नमस्कारः। दशमीश्रेण्याः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं रचनात्मकं लेखनम् इति विषयं पठामः। अस्य अभ्यासस्य द्वितीये भागे वयं रिक्तस्थानपूर्त्यर्थं संवादाः इति विषयं पठामः। रिक्तस्थानपूर्त्यर्थं बिन्दुद्वयं स्मरणीभवतु। प्रथमः बिन्दुः। पूर्वम् इदम् अवगन्तव्यं यत् संवादस्य विषयः कः। द्वितीयः बिन्दुः। उत्तरप्राप्त्यर्थं रिक्तस्थानात् पूर्वपङ्क्तिः का अस्ति, अग्रिमपङ्क्तिः च का अस्ति इति अवश्यम् अवलोकनीयम्। अधुना संवादं पठामः। कुत्र कुत्र च रिक्तस्थानं वर्तते इत्यपि अवगच्छामः। गृञ्जनलाभाः। निम्नलिखितसंवादे रिक्तस्थानानि पूरयन्तु। स्वीकरोतु स्वीकरोतु स्वास्थ्यवर्धकानि, रक्तवर्णानि, कोमलानि, गृञ्जनानि। एतानि पित्तं शमयन्ति, रक्तं वर्धयन्ति च। अयि त्वम् असि। मया तु गुणाः अपि वर्णनीयाः। अहं प्राकृतिकचिकित्सकस्य पुत्री अस्मि। शोभनम्। गृञ्जनानां मूल्यम् एकवारमेव वदामि। 5 रूप्यकैः किलोमितानि। अधिकं ननु? 4 रूप्यकाणि। नैव नैव, त्वं तु विनामूल्येनैव वाञ्छसि किल। 5 किलोमितं ददामि। गृञ्जनपाकार्थं वाञ्छते किम्? आम्, बालेभ्यः बहु रोचते। अधुना रिक्तस्थानानि पूरयामः। प्रथमं रिक्तस्थानं वर्तते अयि, त्वम्, असि इति। रिक्तस्थानं कथं पूरणीयम् इति चिन्तयामः। रिक्तस्थानात् पूर्वतनं वाक्यं पठामः चेत् अत्र शाकविक्रेत्री गृञ्जनानाम् औषधीयान् गुणान् वर्णयन्ती अस्ति। औषधीनां गुणानां विषये कः जानाति? चिकित्सकः। चिकित्सकः इति पदस्य स्त्रीलिङ्गं पदं भवति चिकित्सिका इति। अतः रिक्तस्थाने चिकित्सिका इति पदं पूरयामः। रिक्तस्थानस्य पूरणेन वाक्यं भवति अयि, त्वं चिकित्सिका असि। द्वितीयं रिक्तस्थानं वर्तते गृञ्जनानाम् इति। अस्य रिक्तपदस्य पूर्त्यर्थम् अग्रिमं वाक्यम् एकवारं पठामः। अग्रिमं वाक्यं वर्तते मूल्यम् एकवारमेव वदामि। 5 रूप्यकैः किलोमितानि इति। अस्मिन् वाक्ये मूल्यम् इति आगतम्। सुरभिः अपि गृञ्जनानां मूल्यम् अवगन्तुम् इच्छति। अतः अत्र मूल्यं किम् इति पदं पूरयामः। अस्मिन् रिक्तस्थाने मूल्यं किम् इति शब्दस्य पूरणेन वाक्यं भवति शोभनम्। गृञ्जनानां मूल्यं किम् इति। तृतीयं रिक्तस्थानं पश्यामः। अस्य रिक्तपदस्य पूर्त्यर्थं पूर्वम् अग्रिमं वाक्यं पठामः। अग्रिमं वाक्यं वर्तते 4 रूप्यकाणि। नैव नैव, त्वं तु विनामूल्येन एव वाञ्छसि किल इति। सुरभिः अत्र 4 रूप्यकाणि दातुम् इच्छति। अतः रिक्तस्थाने अहं 4 रूप्यकाणि दास्यामि इति वाक्यं पूरयामः। अधुना वाक्यं भवति अधिकं ननु, अहं 4 रूप्यकाणि दास्यामि। चतुर्थं रिक्तस्थानं पश्यामः। अस्य रिक्तपदस्य पूर्त्यर्थम् अग्रिमं वाक्यं पूर्वं पठामः। अग्रिमं वाक्यं वर्तते 5 किलोमितं ददामि। गृञ्जनपाकार्थं वाञ्छसि किल इति।
रिक्तस्थानस्य उत्तरम् अस्मिन्नेव वाक्ये अस्ति। शाकविक्रेत्री 5 किलोमितं ददामि इति वदति खलु। अतः रिक्तस्थाने मह्यं 5 किलोमितं ददातु इति वाक्यं पूरयामः। उपरितनं वाक्यं पठित्वा ज्ञानं भवति यत् पञ्चमे रिक्तस्थाने पाकविशेषः शब्दः अपेक्षितः अस्ति। गृञ्जनानां किं किं पाकं कर्तुं शक्नुमः? गृञ्जनानां शाकं मधुरं च कर्तुं शक्नुमः। गृञ्जनानां मधुरं सर्वेभ्यः रोचते। अतः अस्मिन् रिक्तस्थाने गृञ्जनानां मधुरम् इति पदे पूरयामः। अधुना पुनः सम्पूर्णं संवादं पठामः। गृञ्जनलाभाः। स्वीकरोतु स्वीकरोतु स्वास्थ्यवर्धकानि रक्तवर्णानि कोमलानि गृञ्जनानि। एतानि पित्तं शमयन्ति रक्तं वर्धयन्ति च। अयि त्वं चिकित्सिका असि। मया तु गुणाः अपि वर्णनीयाः। अहं प्राकृतिकचिकित्सकस्य पुत्री अस्मि। शोभनम्। गृञ्जनानां मूल्यं किम्? मूल्यम् एकवारमेव वदामि। 5 रूप्यकैः किलोमितानि। अधिकं ननु? अहं 4 रूप्यकाणि दास्यामि। 4 रूप्यकाणि? नैव नैव, त्वं तु विनामूल्येनैव वाञ्छसि किल। मह्यं 5 किलोमितं ददातु। 5 किलोमितं ददामि। गृञ्जनपाकार्थं वाञ्छते किम्? आम्, बालेभ्यः गृञ्जनानां मधुरं बहु रोचते। इदानीं द्वितीयं संवादं पठामः। कुत्र कुत्र च रिक्तस्थानानि सन्ति इत्यपि अवगच्छामः। अलं विवादेन। अधोलिखितसंवादे रिक्तस्थानानि पूरयन्तु। भो कुत्र गन्तव्यं? यात्रापत्रं स्वीकरोतु। 2 केन्द्रीयसचिवालयं यावत्। एतानि 10। एते यात्रापत्रे परिवर्तं देहि। रूप्यकद्वयं नास्ति। मम समीपे न अस्ति। यात्रापत्रम् आनय। तस्य पृष्ठे अवशिष्टं राशिं लिखामि। कुतः? राजीव चतुष्पथे स्थितात् कार्यालयात् एव प्राप्स्यते। विचित्रा व्यवस्था। प्राप्त्यर्थं पुनः 10 रूप्यकाणां व्ययः समयहानिः च। अहं किं करवाणि? मम समीपे रूप्यकद्वयं नास्ति। सोमेश, अलं विवादेन एतानि 8 रूप्यकाणि दीयन्ताम्। धन्यवादाः। जनतायाः सहयोगः इत्थम् एव सर्वत्र अपेक्षितः। अधुना रिक्तस्थानानि पूरयामः। प्रथमस्य रिक्तस्थानस्य सम्बन्धः पूर्वतनवाक्येन सह अस्ति। बस् संवाहकः सर्वान् सूचयति यत् यात्रापत्रं स्वीकुर्वन्तु इति। सोमेशः बस् संवाहकं यात्रापत्रे ददातु इति वदति। अतः रिक्तस्थाने यात्रापत्रे ददातु इति वाक्यं पूरयामः। अग्रिमस्य रिक्तस्थानस्य सम्बन्धः अपि अनेन एव वाक्येन सह वर्तते। बस् संवाहकः धनं स्वीकृत्यैव यात्रापत्रं ददाति। सोमेशः बस् संवाहकं रूप्यकाणि स्वीकरोतु इति वदति। अतः रूप्यकाणि स्वीकरोतु इति वाक्यं रिक्तस्थाने पूरयामः। अग्रिमं रिक्तस्थानं पश्यामः। अस्य रिक्तस्थानस्य पूर्त्यर्थं पूर्वतनं वाक्यम् एकवारम् अवलोकयामः। अत्र बस् संवाहकः सोमेशं वदति यत् परिवर्तं देहि, रूप्यकद्वयं नास्ति इति। परिवर्तम् इत्युक्ते खुले पैसे इति। सोमेशस्य समीपे अपि परिवर्तं नास्ति। सोमेशः बस् संवाहकं वदति यत् परिवर्तं न अस्ति इति। अतः रिक्तस्थाने परिवर्तम् इति एव पदं
पूरयामः। अधुना अग्रिमं रिक्तस्थानं पश्यामः। उपरितनवाक्ये बससंवाहकः सोमेशं वदति यत् यात्रापत्रम् आनय, तस्य पृष्ठे अवशिष्टं राशिं लिखामि इति। अधुना सोमेशस्य जिज्ञासा वर्तते, अतः सः बस्संवाहकं पृच्छति यत् कुतः राशिः प्राप्स्यते इति। यतोहि अग्रिमे वाक्ये बस्संवाहकः वदति यत् राजीवचतुष्पथे स्थितात् कार्यालयात् एव प्राप्स्यते, अतः रिक्तस्थाने राशिः प्राप्स्यते इति पूरयामः। अग्रिमं रिक्तस्थानं पश्यामः। अस्मिन् रिक्तस्थाने रूप्यकद्वयस्य इति पदं समीचीनम् अस्ति, यतोहि विवादः रूप्यकद्वयस्य एव प्रचलति, अतः रिक्तस्थाने रूप्यकद्वयस्य इति पदं पूरयामः। अधुना सम्पूर्णं संवादं पुनः पठामः। अलं विवादेन। भो कुत्र गन्तव्यं? यात्रापत्रं स्वीकरोतु। 2 यात्रापत्रे ददातु, केन्द्रीयसचिवालयं यावत्। एतानि 10 रूप्यकाणि स्वीकरोतु। एते यात्रापत्रे परिवर्तं देहि, रूप्यकद्वयं नास्ति। मम समीपे परिवर्तं न अस्ति। यात्रापत्रम् आनय, तस्य पृष्ठे अवशिष्टं राशिं लिखामि। कुतः राशिः प्राप्स्यते? राजीवचतुष्पथे स्थितात् कार्यालयात् एव प्राप्स्यते। विचित्रा व्यवस्था। रूप्यकद्वयस्य प्राप्त्यर्थं पुनः 10 रूप्यकाणां व्ययः, समयहानिः च। अहं किं करवाणि? मम समीपे रूप्यकद्वयं नास्ति। सोमेश, अलं विवादेन एतानि 8 रूप्यकाणि दीयन्ताम्। धन्यवादाः। जनतायाः सहयोगः इत्थम् एव सर्वत्र अपेक्षितः। अधुना तृतीयं संवादं पठामः। अस्मिन् कुत्र कुत्र रिक्तपदानि सन्ति तानि अपि पश्यामः। यातायातनियमानां पालनम्। अधोलिखितसंवादे रिक्तस्थानानि पूरयन्तु। नगेन्द्रः द्विचक्रिकया गच्छति। विरम विरम, किं न पश्यसि रक्तविद्युत्सङ्केतम्? क्षम्यताम्। विद्यालयं प्रति गन्तव्यम् इति तु समुचितं कारणं नास्ति। किं करोमि? अद्य परीक्षा अस्ति, तर्हि गृहात् 10 निमेषपूर्वम् एव प्रस्थानं करणीयम्। अद्य तावत् कथं क्षमे? शीघ्रं 100 रूप्यकाणि प्रयच्छ। कृपया, अद्य तु मम समीपे। बाढं गच्छ अधुना। भविष्ये कदापि यातायातनियमानाम् उल्लङ्घनं न करणीयम्। भवतां सुरक्षार्थम् एव एते नियमाः सन्ति। उपकृतः अस्मि। भविष्ये कदापि इत्थं न आचरिष्यामि। अधुना रिक्तस्थानानि पूरयामः। प्रथमं रिक्तस्थानं पश्यामः। अत्र किं वाक्यं पूरणीयम् इति अग्रिमं वाक्यं पठित्वा स्पष्टं ज्ञानं भवति। अग्रिमं वाक्यं वर्तते यत् विद्यालयं प्रति गन्तव्यम् इति। अतः रिक्तस्थाने विद्यालयं प्रति गन्तव्यम् इति वाक्यं पूरयामः। अग्रिमं रिक्तस्थानं पश्यामः। अस्य रिक्तस्थानस्य उत्तरम् अपि अग्रिमे एव वाक्ये अस्ति। अग्रिमं वाक्यम् अस्ति परीक्षा अस्ति, तर्हि गृहात् 10 निमेषपूर्वमेव प्रस्थानं करणीयम् इति। अस्य वाक्यस्य पठनेन ज्ञानं भवति यत् रिक्तस्थाने किं वाक्यं भवेत् इति। अधुना वदन्तु, रिक्तस्थाने किं वाक्यं पूरयामः? आम्, शोभनम्, परीक्षा अस्ति इति वाक्यं पूरयामः। अग्रिमं रिक्तस्थानं पश्यामः। अस्य रिक्तस्थानस्य उत्तरम् अपि अग्रिमं वाक्यं पठित्वा एव प्राप्स्यते।
अग्रिमं वाक्यं वर्तते कथं क्षमे शीघ्रं 100 रूप्यकाणि प्रयच्छ इति। वाक्यं पठित्वा भवतां ज्ञानं जातं स्यात् यत् अत्र किं पदं पूरणीयम् इति। यदा वयं दोषं कुर्मः तदा वयं किं वदामः? सम्यक् क्षम्यताम् इति वदामः। अतः रिक्तस्थाने क्षम्यताम् इति पदं पूरयामः। अग्रिमं रिक्तस्थानं पश्यामः। अस्य रिक्तस्थानस्य सम्बन्धः पूर्वतनवाक्येन सह वर्तते। अस्मिन् वाक्ये आरक्षकः नगेन्द्रं 100 रूप्यकाणि दण्डयति। दण्डकारणात् वयं भयं प्राप्नुमः खलु? तदा वयं किं वदामः? आम्, सम्यक्। तदा वयं क्षम्यताम् इति वदामः। अतः रिक्तस्थाने क्षम्यताम् इति पदं पूरयामः। अग्रिमं रिक्तपदं पश्यामः। अस्य रिक्तपदस्य एव वाक्यम् एकवारं पुनः वदामः। वाक्यं वर्तते अद्य तु मम समीपे इति। अत्र काचित् क्रिया अपेक्षिता अस्ति। आरक्षकः नगेन्द्रं 100 रूप्यकाणि दातुं वदति ननु? नगेन्द्रस्य समीपे 100 रूप्यकाणि सन्ति किम्? न, नगेन्द्रस्य समीपे 100 रूप्यकाणि न सन्ति। अधुना रिक्तस्थाने 100 रूप्यकाणि न सन्ति इति क्रियापदं पूरयामः। अधुना पुनः सम्पूर्णं संवादं पठामः। यातायातनियमानां पालनम्। नगेन्द्रः द्विचक्रिकया गच्छति। विरम विरम, किं न पश्यसि रक्तविद्युत्सङ्केतम्? क्षम्यताम्, विद्यालयं प्रति गन्तव्यम्। विद्यालयं प्रति गन्तव्यम् इति तु समुचितं कारणं नास्ति। किं करोमि? अद्य परीक्षा अस्ति। परीक्षा अस्ति तर्हि गृहात् 10 निमेषपूर्वम् एव प्रस्थानं करणीयम्। अद्य तावत् क्षम्यताम्। कथं क्षमे? शीघ्रं 100 रूप्यकाणि प्रयच्छ। कृपया क्षम्यताम्, अद्य तु मम समीपे 100 रूप्यकाणि न सन्ति। बाढं गच्छ अधुना। भविष्ये कदापि यातायातनियमानाम् उल्लङ्घनं न करणीयम्। भवतां सुरक्षार्थम् एव एते नियमाः सन्ति। उपकृतः अस्मि। भविष्ये कदापि इत्थं न आचरिष्यामि। अग्रिमं संवादं पठामः। रिक्तस्थानानि कुत्र कुत्र सन्ति इत्यपि अवगच्छामः। आरोग्यं परमं सुखम्। अधोलिखितसंवादे रिक्तस्थानानि पूरयन्तु। आगच्छ पुत्रे, किं जातं? ज्वरः अस्ति किम्? महोदय, एवं ज्वरः न अस्ति, उदरे पीडा वर्तते। ह्यः किं भक्षितम्? अरे, आपणे आलूकस्य पिष्टिकाः खादिताः। किं न जानासि? वर्षर्तौ आपणे खाद्यवस्तूनि न खादितव्यानि। एतत् चूर्णं स्वीकरोतु। अरे नहीं, कटु न अस्ति। पुनरपि औषधीकृते स्वादः न गणनीयः। कतिवारम्? दिने 3 वारम् 1 चमसमात्रम् उष्णजलेन ग्रहीतव्यम्। पुनः आगमनस्य आवश्यकता एव न भविष्यति। स्वास्थ्यं प्रति भविष्ये सावधाना भव। आरोग्यं परमं सुखम्। धन्यवादः, प्रणमामि। अधुना रिक्तस्थानानि पूरयामः। प्रथमस्य रिक्तस्थानस्य उत्तरम् अग्रिमे वाक्ये वर्तते। अग्रिमं वाक्यं वर्तते एवं ज्वरः न अस्ति, उदरे पीडा वर्तते इति। सूनृतायाः उदरे पीडा वर्तते, अतः रिक्तस्थाने उदरे पीडा वर्तते इति वाक्यं पूरयामः।
द्वितीयं रिक्तस्थानं पश्यामः। अस्य रिक्तस्थानस्य उत्तरम् अपि अग्रिमे वाक्ये वर्तते। अग्रिमं वाक्यं वर्तते, अहो, आपणे आलुकस्य पिष्टिकाः खादिताः इति। सूनृतया आपणे आलुकस्य पिष्टिकाः खादिताः। अतः रिक्तस्थाने आपणे आलुकस्य पिष्टिकाः खादिताः इति वाक्यं पूरयामः। तृतीयं रिक्तस्थानं पश्यामः। अस्य रिक्तस्थानस्य उत्तरम् अपि अग्रिमे वाक्ये अस्ति। अग्रिमं वाक्यं वर्तते, अरे न हि कटु न अस्ति इति। सूनृता वदति यत् चूर्णं कटु अस्ति इति। अतः रिक्तस्थाने चूर्णं कटु अस्ति इति वाक्यं पूरयामः। चतुर्थं रिक्तस्थानं पश्यामः। सूनृता ज्ञातुम् इच्छति यत् औषधं कतिवारं दिने ग्रहीतव्यम् इति। अतः रिक्तस्थाने दिने ग्रहीतव्यम् इति वाक्यं पूरयामः। अग्रिमं रिक्तस्थानं पश्यामः। सूनृता वैद्यं पृच्छति, पुनः कदा आगन्तव्यम् इति। अतः रिक्तस्थाने पुनः कदा आगन्तव्यम् इति वाक्यं पूरयामः। अधुना सम्पूर्णं संवादं पठामः। आरोग्यं परमं सुखम्। आगच्छ पुत्री, किं जातं? ज्वरः अस्ति किम्? महोदय, उदरे पीडा अस्ति। एवं, ज्वरः न अस्ति, उदरे पीडा वर्तते। ह्यः किं भक्षितम्? आपणे आलुकस्य पिष्टिकाः खादिताः। अरे, आपणे आलुकस्य पिष्टिकाः खादिताः? किं न जानासि? वर्षर्तौ आपणे खाद्यवस्तूनि न खादितव्यानि। एतत् चूर्णं स्वीकरोतु। चूर्णं कटु अस्ति। अरे नहीं, कटु न अस्ति। पुनरपि औषधीकृते स्वादः न गणनीयः। कतिवारं दिने ग्रहीतव्यम्? दिने 3 वारम्, 1 चमसमात्रम् उष्णजलेन ग्रहीतव्यम्। पुनः कदा आगन्तव्यम्? पुनः आगमनस्य आवश्यकता एव न भविष्यति। स्वास्थ्यं प्रति भविष्ये सावधाना भव। आरोग्यं परमं सुखम्। धन्यवादः, प्रणमामि। अधुना पञ्चमं संवादं पठामः। कुत्र कुत्र रिक्तस्थानानि सन्ति इत्यपि अवलोकयामः। परोपकाराय सतां विभूतयः। अधोलिखितसंवादे रिक्तस्थानानि पूरयामः। नमस्ते, आगच्छतु भवान्, उपविशतु। उपविशामि तावत्। भवतः पितृमहोदयाः गृहे न सन्ति किम्? स तु इदानीमेव चिकित्सालयं गतः। किमर्थम्? नास्ति विशेषं कारणं। सः प्रतिदिनं रुग्णेभ्यः दुग्धं तत्र गच्छति। एवम्? किं प्रतिदिनमेव? आम्, यदा कदा फलानि अपि नयति। महान् अस्ति। किमत्र परोपकारः? एतत्तु अस्माकं कर्तव्यमेव। धन्योऽहं यत् एतेषाम् अद्य। नहि, अद्य दर्शनं न भविष्यति, यतः सः ततः एव कार्यालयं प्रति गमिष्यति। गच्छति? प्रतिदिनं 8 वादने एव। श्वः 8 वादने एव आगमिष्यामि। कृपया निवेदय, तस्य बालमित्रं सुरेन्द्रः आगतः आसीत्। अवश्यमेव कथयिष्यामि। नमस्ते। अधुना रिक्तस्थानानि पूरयामः। प्रथमं रिक्तस्थानं पश्यामः। अस्मिन् रिक्तस्थाने अतिथिः चिकित्सालयगमनस्य कारणं ज्ञातुम् इच्छति। अतः सः विशेषं कारणम् अस्ति किम् इति पृच्छति।
रिक्तस्थाने विशेषं कारणम् अस्ति किम् इति वाक्यं पूरयामः। द्वितीयं रिक्तस्थानं पश्यामः। सुधाकरः वदति यत् पितृमहोदयाः चिकित्सालयं दुग्धं दातुं गच्छति, अतः रिक्तस्थाने दातुम् इति पदं पूरयामः। तृतीयं रिक्तस्थानं पश्यामः। अतिथिः पुनः दुग्धं दातुम् इति वाक्यम् उच्चारयति, अतः रिक्तस्थाने दुग्धं दातुम् इति वाक्यं पूरयामः। चतुर्थं रिक्तस्थानं पश्यामः। अग्रिमे वाक्ये अस्य रिक्तस्थानस्य उत्तरं वर्तते। अग्रिमं वाक्यं वर्तते किमत्र परोपकारः? अतिथिः महान् परोपकारः अस्ति इति वदति, अतः रिक्तस्थाने परोपकारः इति पदं पूरयामः। पञ्चमं रिक्तपदं पश्यामः। अग्रिमं वाक्यं पठित्वा स्पष्टं भवति यत् अत्र दर्शनं भविष्यति इति वाक्यम् आवश्यकम्, अतः रिक्तस्थाने दर्शनं भविष्यति इति वाक्यं पूरयामः। अग्रिमं रिक्तपदं पश्यामः। अत्र अतिथिः प्रातः कस्मिन् समये गच्छति इति पृच्छति, अतः रिक्तस्थाने प्रातः कस्मिन् समये इति पूरयामः। मित्राणि, अधुना सम्पूर्णं संवादं पठामः। परोपकाराय सतां विभूतयः। नमस्ते, आगच्छतु भवान्, उपविशतु। उपविशामि तावत्। भवतः पितृमहोदयाः गृहे न सन्ति किम्? स तु इदानीमेव चिकित्सालयं गतः। किमर्थं? विशेषं कारणम् अस्ति किम्? नास्ति विशेषं कारणं। सः प्रतिदिनं रुग्णेभ्यः दुग्धं दातुं तत्र गच्छति। एवं, दुग्धं दातुं? किं प्रतिदिनमेव? आम्, यदा कदा फलानि अपि नयति। महान् परोपकारः अस्ति। किमत्र परोपकारः? एतत्तु अस्माकं कर्तव्यमेव। धन्योऽहं यत् एतेषाम् अद्य दर्शनं भविष्यति। नहि, अद्य दर्शनं न भविष्यति, यतः सः ततः एव कार्यालयं प्रति गमिष्यति। प्रातः कस्मिन् समये गच्छति? प्रतिदिनं 8 वादने एव। श्वः 8 वादने एव आगमिष्यामि। कृपया निवेदय, तस्य बालमित्रं सुरेन्द्रः आगतः आसीत्। अवश्यमेव कथयिष्यामि। नमस्ते। मित्राणि, रचनात्मकं लेखनम् इत्यस्य पाठस्य द्वितीयः भागः अत्रैव समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।